നവഗ്രഹ സ്ത്രോത്രം സർവഗൃഹ പിഴകൾ മാറാനും ആരോഗ്യം ധനം തൊഴിൽ പുരോഗതി എന്നിവേണ്ട എല്ലാ കാര്യങ്ങൾക്കും വളരെ ഉത്തമമാണ് ഈ സ്ത്രോത്രം ജബാ കുങ്കാശം കാശ്യപേം മഹാദ്യുതി തമോരിം സർവപാപ്നം പ്രണതോസ്മി ദിവാകരം ददिशङ्गतुषाराभं क्षीरोदार्णवसम्भवं नमामिशिनं सोमं शम्भोर्मगुडभूषणं धरणिगर्भसम्बुधं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं तं मङ्गलं कलिगाश्यामं। प्रियङ्गुकलिगाश्यामं रूबेणाप्रदिमं बुदं सौम्यं सौम्यगुणोपेतं तं बुदं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीला जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूदं तं नमामी शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यभिमर्दनं सिंहिगागर्भसम्भूधम् तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्घाशं तारगाग्रहमस्तकं रौद्रं रौद्रात्मघं घोरं तं केदुं प्रणमाम्यहम् सूर्याय सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केदवे नमः दिव्यासमुघोद्गीतं यः पडे सुसमाहितं दिवा वा रात्रौ विघ्नशान्तिर्भविष्यति